समङ्गलम् आरब्धव्यं खलु। भवती एवं करोतु, अस्माकं प्रार्थनां करोतु। जयन्ती इति दिवसे भगवद्गीतायाः स्मरणम् अनन्तरं ततः काचित् प्रेरणा एतत्तु अत्यन्तम् अवश्यम् अपेक्षितमस्ति। तेन इदानीं सर्वत्र अद्य गीताजयन्ती इति भिन्नभिन्न उत्सवाः चलन्ति। उत्सवाः उत्तमाः। भगवद्गीता इति एकः प्रेरणाग्रन्थः समस्तमानवगणस्य कृते। तेन कारणेन तद् वस्तुतः अस्माकम् एकजीवनस्य भागः भवेत् इति आशा। तद् आवश्यकमेव अस्ति। कारणं बहुशः भगवद्गीता इति आफ्टर् रिटैर्मेण्ट् पठितुम् एकं पुस्तकमिव लोके प्रचलति। वस्तुतः तत्र कृष्णः अपि युवकः आसीत्, अनन्तरम् अर्जुनः अपि युवकः आसीत्। युवकः कृष्णः युवकाय अर्जुनाय उक्तः सन्देशः एषः, न तु वृद्धानां स्लीपिङ्ग् पिल्स् एतत् वस्तुतः। परन्तु तस्य कियान् उपयोगः भवति इति एकः चिन्तनीयः विषयः। तेन कारणेन तद् अस्माकं मनसि तद् भवेत्। एतद् वस्तुतः एकः जागरणमन्त्रः एषः, एतत् जीवने अग्रे गन्तुं प्रेरणा इति दृष्ट्या वयं भगवद्गीतां पश्यामः। अद्य गीताजयन्ती निमित्तम् अस्माकं वर्गे आरम्भे अहं स्क्रीन् शेर् करिष्यामि। आरम्भे अस्माकं मङ्गलश्लोकः प्रतिदिनम् अस्माकं भवति। तेन सह अद्य वयं भगवद्गीतायाः 12 अध्यायमपि पठित्वा वयम् अग्रे गच्छामः। अद्यतनवर्गस्य आरम्भं कुर्मः। तत्र एवं कुर्मः, वयं अस्माकं सिम्रन् श्लोकान् उच्चारयति, वयं म्यूट् मध्ये भवामः, परन्तु स्वगृहे उपविश्य वयं ध्वनिना सह भवतः गृहजनाः अपि शृण्वन्तु भगवद्गीतायाः 12तम अध्यायः। तदा वयं म्यूट् मध्ये भवामः, सिम्रान् वाचनं कुर्यात्, वयम् अनुवाचनमिति न, वयमपि मिलित्वा तस्मिन्नेव समये वयमपि पठामः। अहम् अत्र 12 अध्यायस्य स्क्रीन् शेर् करिष्यामि। एतद् इदानीं भवतः पुरतः दृश्यते 12 अध्यायः। तर्हि वयम् आरम्भं कुर्मः। सर्वे कृपया म्यूट् कुर्वन्तु। सिम्रन् भवती अन्म्यूट् करोतु। एवम् आरभामहे। हरिः ओम्। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद् भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ओम श्री परमात्मने नमः। अथ 12 अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम्
अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षश्चुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरिः ओम् अस्माकं प्रतिदिनस्य प्रार्थनया सह आरम्भं कुर्मः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् अद्य वयम् आरम्भं कुर्मः। गतदिवसे कृत्यप्रकरणस्य यज याच रुच प्रवचर्चश्च इति सूत्रपर्यन्तम् अस्माभिः अधीतम्। अद्य वयं वचो अशब्दसंज्ञायाम् इति सूत्रात् वयम् इति आरम्भं कुर्मः। तत्र वचः अशब्दसंज्ञायाम् इति द्विपदं सूत्रमस्ति। वचः इति अशब्दसंज्ञायां शब्दस्य संज्ञा शब्दसंज्ञा शब्दस्य संज्ञा शब्दसंज्ञा तत्र षष्ठी तत्पुरुषः भवति। न शब्दसंज्ञा अशब्दसंज्ञा तस्याम् इति अशब्दसंज्ञायाम् इति तस्य शब्दस्य विवरणम्। तदनन्तरं पुनः द्वितीयः शब्दः अस्ति। तत्र वचः इति शब्दः अस्ति। वचः इति पञ्चम्यन्तं पदं, पञ्चम्यन्तम् अस्ति। अशब्दसंज्ञायाम् इति सप्तम्यन्तं पदम् इति पदद्वयमस्ति। अत्र प्रकरणं सप्तमाध्यायस्य तृतीयपादे चलति। स एव विषयः कुत्वनिषेधः। चजोः कु घिण्यतोः इति सूत्रेण यत् कुत्वं भवति तस्य कुत्वस्य निषेधः अत्रापि समानमेव चलति। कस्मिन् प्रत्यये परे ण्ये इति उक्तमस्ति। ण्ये इति तत्र उक्तमस्ति। तत्र वच धातु, वच इति धातु, वच धातोः ण्ये प्रत्यये परे, वच धातोः ण्ये प्रत्यये परे तत्रापि शब्दस्य संज्ञायाः विवक्षा यत्र नास्ति तत्र
शब्दसंज्ञायाः अविवक्षायां तत्र तादृशी विवक्षा न भवति, सः अर्थः न गम्यमानः भवति। तदेव तत्र वचः अशब्दसंज्ञायां ण्यति परतः कुत्वं न भवति इति काशिका। काशिकायां सूत्रार्थः दत्तः। कथं? वचः वच धातोः अशब्दसंज्ञायां यत्र शब्दविषयकसंज्ञा न भवति, शब्दविषयकसंज्ञा इति शब्दशास्त्रसम्बन्धी विषयः, यदा वाक्यं पदम् इत्यादि इत्यादि तादृश अर्थः यत्र न भवति तादृशे सन्दर्भे ण्यत् प्रत्यये परे किं भवति? कुत्वं न भवति इति। अर्थात् चचोः कुखिण्यतोः इति सूत्रेण विधीयमानं कुत्वं न भवति इत्यर्थः। तदेव वस्तुतः स एव अर्थः काशिका। सिद्धान्तकौमुदीकारः अत्र विशेषतया किमपि न उक्तवान्। किमर्थम् इत्युक्ते तत्र सूत्रार्थः तस्य दृष्ट्या तु स्पष्टः। तत्र पश्यामः, तत्र एतद् अत्र बालमनोरमायां तत्र एवमस्ति। बालमनोरमायां किञ्चित् विवरणमस्ति। वच धातोः ण्ये अर्थात् ण्ये प्रत्यये परे कुत्वं न शब्दसंज्ञां वर्जयित्वा इति अर्थः इति मनोरमायाम् अस्ति। एतावदेव एतस्य विवरणमस्ति। तर्हि सूत्रार्थः तु स्पष्टः। वच धातोः ण्यप् प्रत्ययः, ण्यप् प्रत्यये परे चचोः कुखिण्यतोः इति सूत्रेण तत्र किं भवितुमर्हति? तत्र कुत्वं भवितुमर्हति वच धातोः चकारस्य। तस्य निषेधः क्रियते अनेन सूत्रेण। तर्हि तत्र एवं भवति। तत्र उदाहरणमस्ति वाच्यम् इति। वाच्यमाः, अवाच्यमाः इत्यादि तत्र अस्ति। तत्र पश्यामः वयं वच धातुं पश्यामः। वच धातुम् एकवारं वच इति धातु अस्ति खलु, एकनिमेषः। वच इति धातु वच धातु परिभाषणे इति अदादिप्रकरणे अस्ति। धातुपरिचयं वयं पश्यामः। प्रथमं धातुपरिचयः वच इति धातु वच परिभाषणे टु स्पीक्, टु टेल्, टु टाक् इत्यादिषु अर्थेषु अदादिप्रकरणे भवति। तत्र वक्ति वक्तः वचन्ति इति अस्ति, परन्तु तस्य वैशिष्ट्यं नाम अत्र अन्तिप्रत्यये परे न प्रयुज्यते इति केचन पण्डिताः मन्यन्ते। इत्युक्ते तस्य बहुवचने अन्तिप्रत्यये परे इत्युक्ते तिप्तस् झि प्रत्यये परे प्रथमा बहुवचनं, तथा न इति केचन वदन्ति। अन्ति इति न वदन्ति। केचन तु झि प्रत्यये परे न प्रयुज्यते इति कथयन्ति, झि प्रत्ययादेव न भवति इति कथयन्ति। एवं किञ्चित् तत्र भेदः अस्ति एतस्मिन् विषये। यदा वयं तिङन्तप्रकरणं पठामः, तिङन्तप्रकरणे एते विषयाः तत्र पश्यतु। अन्ये केचन बहुवचनस्य प्रत्यये परे रूपाणि न करणीयानि इति प्रतिपादयन्ति। अत्र सौकर्यार्थं सर्वाणि रूपाणि प्रदर्श्यन्ते, परन्तु एतानि सर्वाणि लोके नैव प्रयुज्यन्ते इति ज्ञेयम् इति। तत्र एवमस्ति। अर्थात् वदन्ति इत्येव वक्तव्यमस्ति योग्यं लोके। ते वचन्ति इति प्रयोगः योग्यः नास्ति। सः वक्ति इति प्रयोगः योग्यः, तौ वक्तः इति प्रयोगः योग्यः, ते वचन्ति इति सामान्यतः प्रयोगः नास्ति लोके इति अस्माभिः अवगन्तव्यम्। अत्र किञ्चित् विशिष्टं विवरणमस्ति इति कृत्वा अहं तदुक्तवान्। सामान्यतः ते वदन्ति इति प्रयोगः भवति। ते वदन्ति, ते कथयन्ति इत्यादि प्रयोगः योग्यः। एतद् अस्माभिः ज्ञातव्यम्। एतत् किञ्चित् एतस्य धातोः वैशिष्ट्यं। तर्हि एकवचनं द्विवचनं प्रयोगः लोके प्रसिद्धौ, परन्तु बहुवचनस्य रूपं तथा न प्रयुज्यते। तदेव, परन्तु एतानि सर्वाणि लोके नैव प्रयुज्यन्ते इति ज्ञेयम्। परन्तु वच्मः इत्यादि प्रयोगः अस्ति, तत्र केवलं प्रथमा बहुवचनस्य सामान्यतः एवमस्ति। अस्तु नाम, इदानीं वयं पश्यामः तत्र अस्माकं कः धातुः अस्ति? वच धातु अस्ति। वच इति धातु, अनन्तरं किमस्ति? तत्र ण्यत् प्रत्ययः। वच धातोः अग्रे वच धातोः ऋहलोर्ण्यत् इति सूत्रं स्मरतु।
ऋहलोर्ण्यत् इति सूत्रेण तत्र कः प्रत्ययः ण्यत् प्रत्ययः तदनन्तरं पुनः ण्यत् रैट् एवम् अभवत् वज् धातोः ण्यत् प्रत्ययः ण्यत् प्रत्ययस्य अनुबन्धलोभे किं भवति ण्यत् प्रत्ययस्य अनुबन्धलोभे वच वच अनन्तरं अनन्तरं वच अनन्तरं य इति अभवत् पश्यतु तत्र वस्तुतः किं भवितुमर्हति तत्र ऋहलो ण्यत् अस्ति खलु तर्हि चचोः कुघिण्यतोः इति सूत्रेण अत्र चकारस्य स्थाने कुत्वं भवितुम् अर्हति चकारस्य स्थाने कुत्वं भवितुम् अर्हति इत्युक्ते वच इत्यस्य स्थाने वक इति भवितुम् अर्हति परन्तु अत्र तस्य निषेधः निपात्यते अनेन अनेन वार्तिके अनेन सूत्रेण वचो अशब्दसंज्ञायाम् इति सूत्रेण वचो अशब्दसंज्ञायाम् इति सूत्रेण तस्य तत्र कुत्वनिषेधः निपात्यते तर्हि पुनः किं भवति वच या इति अभवत् इदानीं वयं जानीमः अग्रिमं सूत्रं किमस्ति तत्र उबधा अस्ति अकारः उबधायाम् अस्ति अकारो उबधत्वम् अस्ति इति कृत्वा अत उपधायाः इति सूत्रम् अत उपधायाः इति सूत्रेण तत्र उपधा वृद्धिः भवति उपधा वृद्धिः भवति चेत् वाच या इति भवति वाच या इति भवति तर्हि वाच्य इति प्रातिपदिकं तस्मात् सुप्रत्ययः तदनन्तरं तस्य सुप्रत्ययस्य किं भवति तत्र अमादेशः भवति चेत् तत्र वा च अक्षम्यताम् वाच्य अनन्तरम् अम् रैट् अम् इति भवति वाच्य अम् वाच्यम् इति रूपं भवति अर्थात् प्रथमा एकवचनस्य रूपं वाच्यम् इति इदानीं भवतः पुरतः तत्र रूपमस्ति रैट् अन्यथा किं भवति यदा इदानीं वयं पश्यामः यदा अशब्दसंज्ञार्थे अस्ति एतद् इति उक्तम् अशब्दसंज्ञार्थे अस्ति अशब्दसंज्ञार्थः नास्ति यदि शब्दसंज्ञाविषयः अस्ति चेत् तत्र कुत्वं भवति तत्र वाक्यम् इति रूपं भवति वाक्यम् इति तत्र रूपसिद्धिः भवति अर्थात् यत्र वयम् एतत् पश्यामः यदा तदेव तत्र उक्तं शब्दाख्यायां तु वाक्यम् इति मनोरमायां पश्यतु शब्दाख्यायां तु सिद्धान्तकौमुद्याम् अस्ति शब्दाख्यायां तु वाक्यम् इति प्रयोगः यत्र शब्दः इति अर्थः भवति शब्दसम्बन्धी भवति यदा वाक्यं पदम् इत्यादिकं सर्वं शब्दसम्बन्धी विषयः यत्र शब्दसम्बन्धी विषयः भवति तत्र कुत्वं भवति यत्र शब्दसम्बन्धी विषयः न भवति तत्र कुत्वं न भवति इति वाच्यम् अनन्तरं वाक्यम् इति शब्दद्वयं भिन्नं भिन्नं भवति इति रूपद्वयं भिन्नं भवति इत्यर्थः अग्रिमं सूत्रं प्रयोज्य नियोज्यौ शक्यार्थे इति अग्रिमं सूत्रं प्रयोज्य नियोज्यौ शक्यार्थे इति इदं सूत्रमपि निपातनमस्ति तत्रैव प्रकरणम् अग्रे अनुवर्तते तत्र यदा वयं जानीमः यदा वयम् इदानीं सप्तमाध्यायस्य तृतीयपादे वयं स्मः सप्तमाध्यायस्य तृतीयपादे वयं स्मः तर्हि अग्रिमं सूत्रं तत्र पश्यामः एतत् पश्यतु प्रयोज्य नियोज्यौ शक्यार्थे इति प्रयोज्य नियोज्यौ प्रयोज्यश्च नियोज्यश्च तयोः इतरेतर योगद्वन्द्वः द्वन्द्वसमासः प्रयोज्यश्च नियोज्यश्च प्रयोज्य नियोज्यौ इति अस्ति प्रयोज्य नियोज्यौ इति भवति प्रथमा द्विवचनं तदनन्तरं पुनः द्वितीयः शब्दः अस्ति तत्र शक्यार्थे इति अपरः शब्दः शक्यः अर्थः तत्र एवमस्ति शक्यः अर्थः शक्यार्थः तत्र तस्य विग्रहं शक्यः अर्थः शक्यार्थः तस्मिन् इति शक्यार्थे इति कर्मधारय समासः तत्र कर्मधारय समासः शक्यः अर्थः इति
तत्र शक्यार्थः तस्मिन् शक्यार्थे इति कर्मधारयः अनन्तरम् अनुवृत्ति किमस्ति चचोः कु इत्यादि अनुवृत्ति अस्ति न क्वाहे न क्वादेः इति सूत्रात् न इति अनुवर्तते ण्ये इति अनुवर्तते पूर्वसूत्रात् ण्ये इत्यपि अनुवर्तते तत्सर्वं यथा पूर्वम् अनुवर्तते अङ्गस्य इति अधिकारः अङ्गाधिकारः विषयः अङ्गाधिकारः अङ्गाधिकार विषयकं सूत्रं तत्र अस्ति पश्यतु भवन्तः जानन्ति अङ्गस्य इति सूत्रमस्ति अङ्गाधिकारसूत्रमस्ति तर्हि एतावदस्ति एतस्य विषयस्य अत्र सम्बन्धिविषयाः एते सर्वे सम्बन्धितविषयाः भवन्ति तर्हि तत्र पश्यामः प्रयोज्य नियोज्यौ शक्यार्थे इति अस्ति प्रयोज्य नियोज्यौ शक्यार्थे तत्र किमस्ति ण्यप्रत्यये परे तत्र ण्य इति अस्ति खलु ण्ये इति अस्ति ण्यप्रत्यये परे किं भवति शक्यार्थे अर्थात् यदा यदा शक्यते इत्यर्थे यत्किमपि शक्यते प्रयोज्यम् इति प्रयोक्तुं शक्यः प्रयोज्यः प्रयोक्तुं शक्यः प्रयोज्यः यत्र शक्यार्थः भवति शक्यते इत्यर्थः भवति तत्र प्रपूर्वक युज् धातोः अनन्तरं नि पूर्वक युज् धातोः किं भवति तत्र तत्र कुत्वा भावरूपाणां निपातनं करोति अर्थात् प्रयोज्य इति रूपस्य निपातनम् अस्ति अत्र नियोज्य इति रूपस्यापि प्रयोज्यं नियोज्य प्रयोज्य तत्र कथमस्ति पुल्लिङ्गे अस्ति यदा तद् विशेषनिघ्नः अयं विशेष्यानुसारम् अत्र लिङ्गं भवति तेन कारणेन प्रयोज्यः इति अत्र प्रयुक्तः प्रयोज्यः भृत्यः इत्यादि अर्थे यत्र विशेष पुल्लिङ्गमस्ति अत्रापि पुल्लिङ्गं भवति यत्र पुल्लिङ्गरूपं दत्तमस्ति इति वयमपि पुल्लिङ्गे पश्यामः तर्हि प्रयोज्यः नियोज्यः इति रूपद्वयं निपात्यते निपातनं किमस्ति अत्र अत्र निपातनं नाम चजोः कुखिण्यतोः इति कुत्वस्य अभावः अत्रत्य निपातनविषयः कारणं रूपाणि निपात्यन्ते इति वयं वदामः अत्र किं निपात्यते इति वक्तव्यं भवति अस्माभिः किं निपात्यते अत्र निपातयति इति यदि किमपि नास्ति चेत् निपातनं कथं भवति किमपि निपातयति इति वयं वदामः कश्चन विशेषः अत्र किमपि भवेत् तत्र वस्तुतः चचोः कुखिण्यतोः इति सूत्रेण तत्र कुत्वं भवितुम् अर्हति तत् कुत्वस्य वस्तुतः किं करोति अत्र कुत्वस्य निषेधः क्रियते अत्र कुत्वस्य निषेधः क्रियते तेन प्रयोज्यं नियोज्यम् इति प्रयोज्यः नियोज्यः इति रूपद्वयं तत्र प्राप्नोति तत्र वयं पश्यामः धातुः अस्ति युज् धातु युज् धातुः अस्ति युज् धातु युज् धातोः एवं भवति युज् इति धातु पश्यामः युज् समाधौ अनन्तरं युजिर्योगे युज् संयमने इति त्रिषु स्थानेषु युज् धातु अस्ति युज् समाधौ इति दिवादिगणे अस्ति युजिर् धातु भिन्नं भिन्नम् अस्ति केवलं तस्य अनुबन्धलोके समानं दृश्यते प्रथम धातु केवलं तत्र युज् धातु इति किम् अस्ति तत्र आत्मनेपदी अस्ति अनुदात्त इत् अस्ति युजिर्योगे इति किम् अस्ति तत्र उभयपदी अस्ति उभयपदी इत्युक्ते तत्र स्वरित इत् अस्ति अनन्तरं युज संयमने इत्यपि उभयपदी अस्ति तत्र स्वरित इत् अस्ति तर्हि धातुः केवलं परिचयार्थं वदामि धातुः अन्वन्धलोपानन्तरं युज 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 इति दृश्यते परन्तु त्रयाणामपि रूपेषु भेदः अस्ति अर्थभेदः अस्ति स्वरभेदः अस्ति सर्वमस्ति तत्र युज्यते इति अस्ति तत्र युज्यते इति पश्यामः केवलम् एकवारं तत्र युज् धातोः तत्र एकं निमेषः अत्र एतदस्ति अत्र युजिर्योगे इति अस्ति तदपि पश्यामः कथं भवति इति पश्यामः पश्यतु युनक्ति युक्तः to bind, to restrain, to join, to unite, to apply इत्यादि अर्थः युनक्ति युक्तः युञ्जन्ति इत्यादि अस्माकं विषयः एषः अस्ति अस्माकं विषयः युनक्ति इति युज् धातुः अस्ति अर्थात् उभयपदी युङ्क्ते
नियुज्यते इत्यादि अर्थे सः प्रयोगः भवति युङ्क्ते युञ्क्तः युञ्जन्ति इति भवति इतोपि एक युज् धातुः तद् इदानीं रूपद्वयं दृष्टं भवद्भिः इदानीम् इतोपि एक युज् धातुः अस्ति तस्यापि एकवारं पश्यामः एतदस्ति संयमने पश्यतु योजयति इति रूपं भवति योजयति योजयतः योजयन्ति इति रूपमस्ति एवं युज् धातोः त्रिषु त्रिप्रकारेण रूपाणि सन्ति अस्माकं तु यत्र पूर्वमुक्तं वयं तत्रैव गच्छामः इदानीम् अस्माकम् उदाहरणाय एतदस्ति अस्माकं विषयः तत्र युनक्ति इति युनक्ति युङ्क्तः युञ्जन्ति युनक्षि युङ्क्तः युङ्क्त युनज्मि युनज्वः युनज्मः इति रूपं भवति तत्र युङ्क्ते युञ्जादे इत्यपि रूपमस्ति आत्मनेपदे तर्हि एवमेवमस्ति तर्हि युज् धातोः तत्र किं भवति युज् धातु तत्र उदाहरणमस्ति प्रयोज्यः इति उदाहरणमस्ति प्रयोज्यः इति उदाहरणमस्ति तर्हि प्रयोज्यः इति तत्र किं भवति प्र उपसर्गपूर्वक युज् धातु प्र उपसर्गपूर्वक युज् धातु ततः ण्यत् ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः अनुबन्धलोपे य इति भवति अनुबन्धलोपे य इति भवति अत्र चजोः कु घिण्यतोः इति सूत्रेण जकारस्य स्थाने कुत्वं भवितुम् अर्हति जकारस्य स्थाने कुत्वं भवति चेत् युग प्रयुग इति भवितुम् अर्हति स्म तेन कारणेन तत्र अनेन सूत्रेण किं भवति तस्य कुत्वस्य निषेधः निपात्यते तेन किं भवति तत्र प्र एवम् अभवत् इदानीं प्र इति अस्ति तदनन्तरं पुनः तत्र पुगन्धलघुपथस्य इति गुणः भवति पुगन्धलघुपथस्य इति गुणेन तत्र लघुपथः अस्ति खलु तदा किं भवति प्रयोज इति भवति प्रयोज य इति भवति मिलित्वा प्रयोज्य इति प्रातिपदिकं भवति प्रयोज्य इति प्रातिपदिकं भवति तस्मात् सुप्रत्यये अमादेशे पूर्वरूपे प्रयोज्यम् अथवा पुल्लिङ्गे चेत् सुप्रत्यये ऋत्वे विसर्गे प्रयोज्यः इति रूपं भवति सुप्रत्ययः अनन्तरं सुप्रत्ययस्य पुनः ऋत्वं सुप्रत्ययस्य ऋत्वं तदनन्तरं पुनः तस्य विसर्गः तर्हि प्रयोज्यः इति रूपं भवति सुप्रत्यये ऋत्वे विसर्गे प्रयोज्यः इति रूपं भवति एवमेवं भवता अपरं रूपमपि द्रष्टव्यमस्ति तत्र अपरम् उदाहरणमस्ति किमस्ति नि इति उदाहरणमस्ति नि इति उदाहरणमस्ति तत्र किमपि नास्ति नियोज्य इति तत्रापि भवति एवम् अपरं रूपमपि अस्माकं पुरतः इदानीम् अस्ति नियोज्य नियोज अभवत् एतदपि अभवत् नियोज्य इति सुप्रत्यये ऋत्वे विसर्गे नियोज्यः इति रूपं भवति अग्रे गच्छामः तत्र एवमस्ति नियोज्यः इति रूपमस्ति तत्र अग्रिमं सूत्रमस्ति भोज्यं भक्ष्ये इति अस्ति सूत्र एतस्य सूत्रस्य विवरणं पुनः एतदस्ति प्रयोज्य सूत्रार्थम् एकवारं पश्यामः प्रयोज्य नियोज्य इत्येतौ शब्दौ शक्यार्थे निपत्यताम् एतद् स्पष्टमस्ति तेन कारणेन अहं विवरणं न कृतवान् एतदपि कुत्रापि विशेषतया किमपि वक्तव्यं नास्ति अस्तु नाम अग्रे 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 गच्छामः अग्रिमं सूत्रमस्ति तत्र भोज्यं भक्ष्ये इति अग्रिमं सूत्रं भोज्यं भक्ष्ये इति अग्रिमं सूत्रमस्ति तत्र भवतां पुरतः इदानीं सूत्रं दृश्यते भोज्यम् इति प्रथमा एकवचनं भक्ष्ये इति सप्तमी एकवचनं भोज्यं भक्ष्ये तत्र द्विपदं सूत्रम् एतत् सर्वं पूर्वोक्तप्रकारेण सर्वेषामपि शब्दानाम् अनुवृत्ति अत्रापि अस्ति पूर्वोक्तप्रकारेण चचोः कु न ण्ये इत्यादि सर्वम् अत्रापि यथा पूर्वसूत्रे वयं यथा चर्चितवन्तः ते सर्वे अनुवर्तिविशेषाः अत्रापि भवन्ति अङ्गस्य इति अधिकारः अङ्गाधिकारं सूत्रम् एतत् सूत्रार्थः कः अस्ति भोज्यम् इति भक्ष्ये इति शब्दद्वयमस्ति ने प्रत्यये परे इति अस्ति भोज्यम् इति शब्दः निपात्यते कस्मिन् अर्थे
भक्ष्ये अर्थे, भक्ष्ये अर्थे भोज्यम् इति भुजधातु उभयतापि अर्थः अस्ति। भोग्यम् इति अपि शब्दः अस्ति, भोज्यम् इत्यपि अर्थः शब्दः अस्ति। यदा वाच्यं वाक्यमिव भोज्यं भोग्यं। तत्र भोज्यं नाम अभ्यवहारः, प्रत्यवसानम्, अभ्यवहारः, अभ्यवहारः नाम खादनं, साक्षात् खादनं। भोग्यं नाम भोगः। यदा राज्यं भुनक्ति इत्यादि प्रयोगः भवति खलु, राज्यस्य भोगः भवति, तद् भिन्नं। भोगः इति भिन्नं, भोज्यम् इति भिन्नं। भोज्यं नाम यदा वयम् आदयति इत्यर्थे अथवा अभ्यवहारः इत्युच्यते अथवा प्रत्यवसानम् इत्युच्यते, सः भक्ष्यार्थः। भोग्यं नाम भिन्नः अर्थः। तत्र भोग्यः कम्बळः, यदा किं वदामः कन्स्यूमिङ्ग् इत्यर्थे यदा वयं वदामः खलु, तादृशार्थे अस्ति भोग्यः इति शब्दः। तर्हि एवं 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 भक्ष्ये अर्थे भुजधातोः कः शब्दः? भुजधातोः भोज्यम् इति शब्दः निपात्यते। अत्रापि एवमेवम् अस्ति, ण्यप्रत्ययः भवति। चचोः कुकुण्यतोः इति सूत्रेण तत्रापि कुत्वं भवितुमर्हति, तस्य कुत्वस्य निषेधः क्रियते इति अस्ति। तेन कारणेन अत्र अधिकविवरणस्य आवश्यकता नास्ति। सिद्धान्तकौमुदीकारः अपि तत्र तस्मिन् विषये किमपि तथा न उक्तवान्, परन्तु बालमनोरमायां विवरणम् अस्ति। पश्यतु, भक्ष्ये गम्ये ण्ये भुजेः कुत्वाभावः निपात्यते इति प्रासङ्गिकं सूत्रम्, इति प्रासङ्गिकम् इति तत्र अस्ति। तत्र एवम् अस्ति, तत्र किमपि तथा वक्तव्यं तथा नास्ति। तत्र अस्तु, नाम स्पष्टं स्यात् इति मन्ये। वयम् अग्रे गन्तुं शक्नुमः, कारणं तत्र विशेषतया किमपि नास्ति। धातुः अस्ति भुज धातु। भुज धातोः किं भवति? भुज इति धातु। भुज धातु वयं पश्यामः। भुज भुज एतद् धातु भुज पालन अभ्यवहारयोः इति धातु। पश्यतु, पश्यतु, धातोः वैशिष्ट्यं नाम एतस्यापि धातोः किञ्चित् वैशिष्ट्यमस्ति। किं नाम? धातुः अस्ति स्वरित इत्यस्ति, धातु स्वरित इत्यस्ति। स्वरितञ्जितः तत्र कर्तृभिप्राये क्रियाफले इति वयं जानीमः। तदाधारेण भुजधातोः उभयपदित्वं, तेन परस्मैपदी भवति, आत्मनेपदी, परन्तु अर्थभेदः अस्ति। अयं धातुः पालनम् अस्मिन् अर्थे परस्मैपदी अस्ति, अभ्यवहारः इत्यर्थे आत्मनेपदी भवति। तर्हि तत्र भुनक्ति इति, राज्यं भुनक्ति इति प्रयोगं करोति। राजा राज्यं भुनक्ति इति वक्तव्यं। राजा राज्यं भुङ्क्ते इति वदति चेत् अर्थः भिन्नः भवति। इत्युक्ते राजा उपविश्य पूर्णं राज्यं खादति इत्यर्थः भवति। तेन भुजधातोः प्रयोगे एषः सम्यक् राज्यं भुङ्क्ते इत्युक्ते सः सम्यक् खादति उपविश्य इत्यर्थः भवति राज्यं। तर्हि एतयोः अपि शब्दयोः धातुः एकः अस्ति चेदपि परस्मैपदी अर्थः भिन्नः भवति, आत्मनेपदी अर्थः भिन्नः भवति। तर्हि तदेव भुनक्ति, भुङ्क्तः भुञ्जन्ति इति अत्र आत्मनेपदी भुङ्क्ते। देवदत्तः ओदनं भुङ्क्ते, राजा राज्यं भुनक्ति इति प्रयोगः शुद्धः भवेत् इति अस्ति। अस्तु, नाम तत्र तत्र एवमस्ति। भुजधातु किं तत्र एतस्य प्रक्रिया करणीया वा? आवश्यकता नास्ति इति मन्ये, भवन्तः जानन्ति। तथापि मम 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 सन्तोषाय अहं करिष्यामि। भुजधातु अनन्तरं य इति प्रत्ययः, तत्र पुगन्तलघुपदस्य इति सूत्रेण तत्र गुणः भवति। पुगन्तलघुपदस्य इति सूत्रेण गुणः भवति चेत् भोज इति भवति। भोज य। उपरि कथम् उकारः आगतः? ण्यप्रत्ययः न, ण्यत् प्रत्ययः। तर्हि भोज य इति भवति। तदनन्तरं तत्र भोज्य इति प्रातिपदिकं भवति। भोज्य इति प्रातिपदिकं भवति, सुप्रत्ययः। तदनन्तरम् अम् आदेशः इति, अनन्तरं तत्र किं भवति?
भोज्यम् इति रूपं भवति। भोज्यम् इति रूपं भवति। एवं भवति भोज्यम् इति भुजधातु अनन्तरम् एषा प्रक्रिया भवति। अग्रे गच्छामः। तर्हि अहं पश्यामि इदानीम् एतावत्पर्यन्तं तत्र पश्यतु, इदानीं प्रकृतम् अनुसरति। इदानीं ण्यत् प्रकरणे ऋहलोर्ण्यत् वयं कुतः तत्र वयं दृष्टवन्तः? इदानीम् अस्माकं प्रकरणस्य अन्तिमं सूत्रं वयं दृष्टवन्तः कुत्र आसीत्? भवन्तः अपि किञ्चित् पूर्वं गच्छन्तु। सप्तमाध्यायस्य सूत्राणि एव चलन्ति। वयम् अमावस्यदन्यतरस्याम् इति सूत्रमेव अन्तिमं वयम् अस्माकं प्रकरणं ततः आनुषङ्गिकं प्रकरणं वयम् आगतवन्तः। अस्माभिः पूर्वं दृष्टं 3.1.1.2.2। तर्हि तदनन्तरम् इदानीं तस्मिन्नेव प्रकरणे वयं प्रत्यागच्छामः। तत्र एकं वार्तिकं ण्यत् प्रकरणे लपिदभिभ्यां चेति वक्तव्यम् इति अस्ति। तत्र ण्यत् प्रकरणे ऋहलोर्ण्यत् इति तत्र अस्ति। ण्यत् प्रसङ्गे तत्र किमस्ति? लप् अनन्तरं दभ, तत्र द्वयोः धातोः अपि तत्र उल्लेखः करणीयः इति तत्र वार्तिककारः वदति। तर्हि तत्र किमर्थं अन्यदापि तत्र हलन्तशब्दः अस्ति खलु? तद् हलन्तशब्दः अस्ति खलु? हलन्तशब्दः अस्ति चेत् ऋहलोर्ण्यत् इति सूत्रेण तत्र ण्यत्तु प्रत्ययः स्वयमेव भवति खलु? विशेषतया वार्तिकेन किमर्थं करणीयम् इति एकः प्रश्नः तु भवतां पुरतः स्यात्। किमर्थं? प्रत्ययः कः अस्ति? तत्र ण्यत् अस्ति। तत्र धातुः कीदृशी अस्ति? हलन्तधातुः अस्ति। कीदृशः? हलन्तधातुः अस्ति। तर्हि ऋहलोर्ण्यत् इति सूत्रेणैव तत्र ण्यत्तु प्रत्यये भाव्ये तत्र पुनः किमर्थम् एतेन वार्तिकेन करणीयम् इत्युक्ते तदर्थम् उत्तरमस्ति। तत्र एवमस्ति। एकनिमेषः। तत्र पश्यतु, एकं सूत्रं पश्यतु। पोरदुबधात् इति एकं सूत्रमस्ति। पोरदुबधात् इति सूत्रम्। पोरदुबधात् इति सूत्रे किं प्रतिपादयति इत्युक्ते तत्र अचः कृत् इति अस्ति। तत्र पश्यतु, सूत्र पवर्गान्तात् धातोः अकारोपधात् यत् प्रत्ययः भवति इति अस्ति। पोरदुबधात् इति सूत्रम्। अर्थात् धातु यदि पकारान्तः भवति अनन्तरम् उपधायाम् अकारः अपि भवति तर्हि तस्मात् धातोः कः प्रत्ययः भवति? यत् प्रत्ययः भवति। इदानीं पुनः संशयः भवति। कः संशयः भवति? ममैव संशयः, भवतां कदाचित् न। पुनः संशयः, यदा ण्यत् वा भवतु यत् वा भवतु अवशिष्यते यकारः। तत्र ण्यत् प्रत्ययः भवति चेदपि अनुबन्धलोपे यकारः, यत् प्रत्यये भवति चेदपि अनुबन्धलोपे यकारः। तर्हि प्रत्यये तु भेदः नास्ति, परन्तु तत्र रूपमस्ति लाप्यम् इति रूपमस्ति। लाप्यम् इति भवति। लाप्यम् इति अथ उपधायाः इति तत्र वृद्धि भवेत् यदि ण्यत् अस्ति चेत्। यत् अस्ति चेत् वृद्धि न भवति, लप्यम् इति रूपं भवति, अभीष्टं रूपं न भवति। तत्र अभीष्टरूपनिमित्तं तत्र अनिष्टरूपं भवति। तेन कारणेन तत्र एतदस्ति किं तत्र धातु द्वयं तत्र के धातवः सन्ति? लपि दभिभ्याम् इति अस्ति। लप धातु दभ धातु अस्ति वा न वा इति विषये संशयः अस्ति, परन्तु आचार्यः उक्तवान् इति कृत्वा दभ धातुगणे वयं स्वीकुर्मः। परन्तु धातुपाठे वस्तुतः दभ इति नास्ति। इदानीं पश्यामः अत्र अस्ति वा इति, परन्तु मूल धातुपाठे तु सः नास्ति। तो डब द अस्ति खलु? द अनन्तरं भ। पश्यामः अत्र दभ इति नास्ति। पश्यतु, दभ इति धातु नास्ति, परन्तु आचार्यः
कथयति एतत् दभ इति प्रयोगः आचार्येण कृतः अत्र दभ धातु इति उच्यते तेन कारणेन दभ इति वयं स्वीकुर्मः इति एतत् सर्वम् अहं न वदामि एतत् सर्वं कौमुद्याम् अस्ति पश्यतु भवन्तः कौमुदीं पश्यतु किमस्ति दभि धातुः दभि धातुषु अपठितेऽपि वार्तिकबलात् स्वीकार्यः वार्तिकबलात् स्वीकार्यः इति अस्ति दभ धातु तत्र अपठितोऽपि तत्र पठितं नास्ति तथापि तत्र किं करणीयम् अस्माभिः स्वीकरणीयम् अस्ति इति तेन दभ धातोः कस्मिन् अर्थे इति विषये तु स्पष्टता नास्ति दभ इति अस्ति अस्तु नाम वयं किं पश्यामः इदानीं लाप्यम् इति पश्यामः सः धातुः तु अस्ति एव तर्हि इदानीं किमर्थं तत्र विशेषतया ण्यत्तु प्रत्ययः विहितः पोरदुपधादिति सूत्रेण यत्तु प्रत्यये प्राप्ते तस्य निषेधाय किं एतत् वार्तिकम् इति अस्ति पश्यतु वार्तिकमिदं ऋहलोर् इति सूत्रस्थम् एतत् वार्तिकं कुत्र अस्ति कस्य सूत्रस्य वार्तिकमस्ति एतत् ऋहलोर् इति सूत्रस्य वार्तिकमस्ति सूत्रस्थमस्ति पोरदुपधादिति प्राप्तस्य ण्यत् अपवादस्य यतः अपवादः इति अस्ति तत्र पश्यतु ऋहलोर् इति सूत्रेण ण्यत् प्रत्ययः पोरदुपधादिति सूत्रेण पुनः तस्य अपवादः तस्य पोरदुपधादिति तत्र यत् अपवादः तस्य यतः अपवादः अस्ति ण्यत् अत्र किं वदति तस्य प्रतिप्रसवम् इति वदति खलु प्रतिप्रसवम् इति वदति यदा यदा एक सामान्यसूत्रम् उत्सर्गसूत्रं तदनन्तरं पुनः तस्य अपवादः अपवादस्य अपवादः अपवादस्य अपवादः किं वदति तस्य प्रतिप्रसव इति उच्यते प्रतिप्रसवः इति उच्यते शास्त्रे अत्र प्रतिप्रसवः अस्ति रैट् तर्हि एवमस्ति पश्यामः एवं मनोरमा विवरणं ज्ञातं मनोरमा विवरणम् अत्र वयं समापयामः अस्माकं हस्ते धातु अस्ति लप् इति धातु लप् इति धातु अस्ति लप् धातु अपि न दृश्यते लेप् इत्यादिकमस्ति लप इति साक्षात् न दृश्यते लप व्यक्तायां लप इति अहं कृतवान् कदाचित् एतत् निष्कास्य पश्यामः प्राप्नोति लप व्यक्तायां वयं जानीमः एतत् पश्यतु एतस्य लप इति वयं धातुं श्रुत्वा विलपति प्रलपति इत्यादि शब्दाः भवन्ति खलु एतत् सामान्यतः एषः धातुः उपसर्गपूर्वमेव सामान्यतः प्रयुज्यते विलापः विलपति इत्यादि प्रयोगः प्रलापः सल्लापः इत्यादि इत्यादि शब्दाः भवन्ति तत्सर्वं लप धातोः लप व्यक्तायां वाचि इत्यर्थः लप व्यक्तायां वाचि इति परस्मैपदी धातु भुवादि प्रकरणे लपति लपतः लपन्ति लपति लपथः लपथा लपामि लपावः लपामः इति रूपं भवति तत्र तत्र पश्यामः तत्र लप धातु लप व्यक्तायां वाचि इति अस्ति प्रक्रिया पश्यामः प्रक्रियायां कथं भवति लप इति धातु तस्मात् एतत् पूर्णकथाः इदानीं न भवति अत्र अहं साक्षात् वयं ण्यत् इत्येव स्थापयामः अनेन वार्तिकेन वार्तिकमस्ति वार्तिकस्य उच्चारणमपि भवन्तः एकवारं कुर्वन्तु तत्र किमस्ति ण्यत् प्रकरणे लपि दभिभ्यां चेति वक्तव्यम् इति वार्तिकं ण्यत् प्रकरणे लपि दभिभ्यां चेति वक्तव्यम् इति वार्तिकं तर्हि ण्यत् प्रत्ययः अनन्तरं तत्र किं भवति उपधा दीर्घ अत उपधायाः इति सूत्रेण उपधा वृद्धिः तर्हि किं भवति लाप य इति लाप्य इति भवति लाप य लाप्य इति प्रातिपदिकं भवति तस्मात् प्रातिपदिकात् सुप्रत्यये अमादेशे पूर्वरूपे लाप्यम् इति रूपं भवति लाप्यम् इति तत्र भवति लप व्यक्तायां वाचि
तदनन्तरं पुनः दभ धातुः अस्ति चेत् ततः एवमेवं रूपं भवति, दाभ्यम् इति रूपं भवति। दभ धातोः दाभ्यम् इति रूपं भवति। प्रकरणम् अनुसरामः। अग्रिमं सूत्रमस्ति, ओर् आवश्यके इति सूत्रम्। 2886 ओर् आवश्यके इति सूत्रमस्ति। ओर् आवश्यके इति वयं द्रष्टुं शक्नुमः। इदानीम् ओः आवश्यके इति अस्ति। ओः आवश्यके। ओः इत्युक्ते किमस्ति? ओः इति उवर्णस्य पञ्चम्यन्तं रूपम्। उवर्णः, उवर्णस्य पञ्चम्यन्तं रूपमस्ति ओः इति। तदेव ओः इति पञ्चमी एकवचनं। कस्य पञ्चमी एकवचनं? उ इत्यस्य पञ्चमी एकवचनमस्ति ओः। आवश्यके इति सप्तमी एकवचनम्। आवश्यके इति सप्तमी एकवचनं। ण्यत् इति अनुवर्तते। ण्यत् इति अनुवर्तते। कृत् कृत् ण्यत् इति अनुवर्तते। वयं पश्यामः ऋहलोर्ण्यत् इति सूत्रात् ण्यत् इति अनुवर्तते। तदनन्तरं कृत् इति अस्ति। कृतति एतदपि अभवत्। तदनन्तरं प्रत्ययः परश्च आद्युदात्तश्च कृत्याः। इदानीं प्रकरणम् अस्माकं पूर्वप्रकरणम् आगतं खलु तृतीय अध्यायस्य। एतावत् पर्यन्तं वयम् अङ्गस्य इति अधिकारः आसीत्। इदानीम् अधिकारक्षेत्रं परिवर्तितम्। इदानीं वयं तृतीय अध्याये स्मः इति कृत्वा प्रत्ययः, पश्यतु, प्रत्ययः अनन्तरं परश्च, एतदपि अस्ति सूत्रं, परश्च आद्युदात्तश्च, एतत् सर्वम् अत्र एतस्य सर्वस्यापि तत्र कृत्य इति भवति, धातोः इति अधिकारः भवति। एते सर्वे अधिकाराः इदानीम् आगताः सन्ति। रैट्। अवश्यं भावः इति आवश्यकम्। आवश्यकम् इत्युक्ते कः अर्थः? अवश्यं भावः, आवश्यकम् इत्यर्थः। अवश्यं भावः इति आवश्यकम्। उवर्णान्तात् धातोः ण्यत् प्रत्ययः भवति आवश्यके द्योत्ये। आवश्यके द्योत्ये। अचो यत् इति अस्ति। अचो यत् इत्यस्य अपवादः अस्ति एषः। अन्यथा स्वरान्त धातोः यत् प्रत्ययः भवति खलु। अचो यत् इति सूत्रमस्ति। अचो यत् इति सूत्रस्य अपवादः अस्ति एषः। कीदृश धातु? उवर्णान्त धातु। उवर्णान्त धातु। उवर्णान्तात् धातोः ण्यत् प्रत्ययः भवति आवश्यके द्योत्ये इति। यत्र आवश्यके द्योत्ये, यदा अवश्यं भावः इति यत्र भवति तत्र तत्रैव करोति तत्र। यदा उदाहरणं लाव्यं पाव्यम् इति उदाहरणद्वयं। सिद्धान्तकौमुद्यां किमस्ति? उवर्णान्तात् धातोः ण्यत् स्यात् अवश्यं भावे द्योत्ये इति सूत्रार्थः दत्तः अस्ति। तत्र पश्यतु, उवर्णान्तात् धातोः ण्यत् स्यात् अवश्यं भावे द्योत्ये इति अस्ति। समानार्थः काशिकायाम् एतदेव अस्ति। अस्मिन् विषये मनोरमा तु नास्ति। पश्यामः, रूपं पश्यामः। यदा अवश्यं भावः अस्ति तत्र कः धातुः अस्ति? लूञ् धातुः अस्ति न? लूञ्छेदने इति। लूञ्छेदने इति धातुः अस्ति। लूञ्छेदने इति धातुः। लूञ्छेदने लुनाति इति रूपं। लूञ्छेदने ञित् अस्ति। ञित् अस्ति चेत् उभयपदी भवति। सुरितञितः कर्तृभिप्राये क्रियाफले उभयपदी भवति। क्रियादिगणे लुनाति, लुनीतः, लुनन्ति, लुनीते, लुनाते इत्यपि रूपं तत्र अस्ति। भवन्तः तद् द्रष्टुं शक्नुवन्ति। लुनीते, लुनाते, लुनते, लुनीशे, लुनाथे, लुनीध्वे, लुने, लुनीवहे, लुनीमहे इति अस्ति। लूञ् धातु। ततः अवश्यं, यदा अवश्यं कर्तितव्यम्, अवश्यं कर्तितव्यम् इत्यर्थे, अवश्यं कर्तितव्यम् इत्यर्थे लूञ् धातोः किं भवति? तत्र
धातुः अस्ति लूञ् धातु ञकारः इत्यस्ति तर्हि लू इति अवशिष्यते ततः ण्यत् प्रत्ययः लूया इति भवति लूया इति अस्ति लूया इति स्थिते तत्र तत्र किं भवति तत्र ञित् णित् प्रत्यये परे अजन्तस्य तत्र एतत् अचः अचः किं भवति वृद्धिः भवति किम् अचोञिणिति इति सूत्रमस्ति अचोञिणिति इति सूत्रेण तत्र किं भवति अचोञिणिति इति सूत्रेण किं भवति वृद्धिः भवति तर्हि वृद्धिः भवति चेत् किं भवति उ इत्यस्य वृद्धिः भवति चेत् लौ इति भवति तत्र एवं भवति लौ अनन्तरं य इति भवति राइट तर्हि औकारस्य स्थाने आवादेशः भवति औकारस्य स्थाने आवादेशः भवति सूत्रं भवन्तः स्मरन्ति वा किं सूत्रमस्ति वान्तोयि प्रत्यये वान्तोयि प्रत्यये वान्त वान्त आदेशः भवति यादौ प्रत्यये परे वान्दौ आदेशौ स्तः इत्युक्ते य प्रत्यये एकनिमेषं केचन अत्र केचन उपविष्टाः कदाचित् नवीनाः भवन्ति चेत् येषां ध्यानार्थम् अहम् एतं सूत्रमपि दर्शयामि एतदस्ति सूत्रं वान्तोयि प्रत्यये इति सूत्रमस्ति पश्यतु वान्तोयि प्रत्यये इति सूत्रमस्ति तेन सूत्रेण अत्र एवं भवति भवतु पश्यतु उदाहरणार्थम् अत्र पश्यतु गो इति अस्ति तदनन्तरं यत् इति अस्ति पश्यतु अत्र गो इति अत्र यत् यकारादि प्रत्ययः अस्ति परे अर्थात् अत्र परप्रत्ययः यकारेण यः प्रत्ययः अस्ति यकारेण आरभते तेन कारणेन तत्र किं भवति ओकारस्य स्थाने अवु भवति तर्हि गव्य इति प्रातिपदिकं भवति नौ यत् इत्यत्र नाव्य इति प्रातिपदिकं भवति पश्यतु नौ अनन्तरं यत् तत्र किं भवति औकारस्य स्थाने आवादेशः भवति ओकारस्य स्थाने औकार यदा इदानीम् अहम् अड्वर्टैस्मेण्ट् करोमि इतोपि अधिक जानकारी के लिए श्वः प्रातःकाले मम सन्धिवर्गं प्रति आगच्छतु इति इदानीम् एक अड्वर्टैस्मेण्ट् अस्ति एतस्मिन् विषये अधिकज्ञानाय श्वः वस्तुतः वान्तप्रत्ययानां विषयः अस्ति सन्धिवर्गे तर्हि तदर्थं श्वस्तन सन्धिवर्गे इतोपि विवरणं भवति वान्दोयि प्रत्ययस्य राइट लौ या इति अभवत् तर्हि तत्र किं भवति आवादेशः भवति चेत् तत्र लाव इति भवति लाव इति भवति लाव या इति भवति अनन्तरं तत्र मिलित्वा संहितायां लाव्य इति प्रातिपदिकं भवति लाव्य इति प्रातिपदिकं भवति तदनन्तरं सुप्रत्ययः सुप्रत्ययानन्तरं पुनः आम आदेशः तदनन्तरं तस्य पूर्वरूपे भवति लाव्यम् इति रूपं भवति लाव्यम् एवं रूपस्थितिः लाव्यम् इति रूपम् एवमेव पूतः पाव्यम् इति रूपं भवति अवश्यं पवित्रीकरणीयम् इत्यर्थे अवश्यं पवित्रीकरणीयम् इत्यर्थे पाव्यम् इति शब्दः धातुः अस्ति धातुः कः अस्ति पू धातुः अस्ति पूज्यपवने पू धातुः अस्ति तत्र अत्र करणीयमस्ति तत्र पूज्यपवने इति धातुः अस्ति पूज्यपवने इति धातोः तत्र पूज्यपवने अस्ति पूङ्गपवने अपि अस्ति तत्र पू इति द्वयमस्ति पूङ्गपवने पश्यामः केवलं कौतुकाय किं रूपं भवति कः भेदः पश्यतु एतस्य रूपम् एवमस्ति पूङ्गपवने इति पवते पवेते पवन्ते इति रूपं भवति अपरपू किमस्ति इति पश्यामः पश्यतु पूज्यपवने इति भवति पुनाति पुनाति पुनीतः पुनन्ति इति भवति कदाचित् जीवने कदापि स्मरणे भवति पू इति द्वयं भवति एकं भवति वा इत्यादिकं तर्हि पुनाति पुनीतः पुनन्ति पुनासि पुनीतः पुनीता पुनामि पुनीवः पुनीमः वैशिष्ट्यं नाम उभयपदी अस्ति
उभयमध्ये अस्ति किञ्चित् कालानन्तरं कदाचित् भवन्तः स्मरेयुः यदा अरे प्रातःकाले 6:30 बहु शैत्ये वयम् उपविश्य पू इति द्वयमस्ति इति वयं श्रुतवन्तः इति एकवारं कदाचित् स्मरणं भवेत् इति मम कथनस्य आशयः। पुनीते पुनाते इति अस्तु नाम एवम् अत्र रूपं तु एवमेवं भवति। तत्र लु इत्यस्य स्थाने अस्माभिः किं करणीयं पू इति करणीयं भवति। तदनन्तरं तावदेव पू अनन्तरं पौ अनन्तरं तत्र किं भवति पाव पाव तदनन्तरं पाव्य एवं पाव्य इति रूपं भवति रैट् पाव्यम् इति रूपम् अभवत् एवं पुण्यपवने इत्यस्मात् ण्यत् प्रत्यये पाव्यम् इति रूपमस्ति एवं रूपद्वयमस्ति तत्र अग्रिमं सूत्रमस्ति तत्र किमस्ति आसु आसु युवा पि आसु यु अरे यत्र भिन्न भिन्न धातवः सन्ति आसु यु वपि रपि त्रपि चम इति धातवः तत्र आसु तत्र किं किम् अस्ति आसुश्च युश्च वपिश्च रपिश्च त्रपिश्च चम च तत्र बहवः धातवः अत्र सन्ति बहवः अत्र धातवः सन्ति तत्र एवमस्ति एकनिमेषः 2887 रैट् पश्यतु धातुं पश्यामः पूर्णं सूत्रं पश्यामः पश्यतु आसु अत्र किमर्थं सः एवं कृतवान् इति न जानाति यु इत्यपि धातुः अस्ति यु धातोः याव्यम् इति रूपं भवति आसु यु वपि रपि लपि त्रपि चमः इति पञ्चमी एकवचनं तत्र किमस्ति आसुश्च युश्च वपिश्च रपिश्च त्रपिश्च चम च तेषां समाहारद्वन्द्वः आसु युवा आसु युवापि रपि त्रपिचम् इति तत्र तस्मात् पञ्चमी एकवचनम् एतेभ्यः धातुभ्यः च इति अव्ययम् सूत्रस्य उच्चारणम् एतस्य उच्चारणं श्रोतुम् आनन्दः भवति तत्र ण्यत् प्रत्ययः विधीयते अनेन सूत्रेण ण्यत् प्रत्ययः विधीयते एतेभ्यः धातुभ्यः तत्र आङ्पूर्वक सु धातु तदनन्तरं यु धातु वप रप त्रप अनन्तरं चम एतेभ्यः तत्र किं भवति एतेभ्यः ण्यत् प्रत्ययः विधीयते इति अस्ति एतेन सूत्रेण तत्र भिन्न भिन्न सन्दर्भेषु एतस्य विवरणम् अस्ति तत्र प्रथममस्ति तत्र सु धातु अस्ति किमर्थं सु धातु अचो यत् भवति खलु तत्र सु इति धातोः अचो यत् इति यत् प्रत्ययः भवितुम् अर्हति कारणं हलन्द अचन्द धातु अस्ति इति कृत्वा तत्र किं भवितुम् अर्हति तत्र एतद् भवितुम् अर्हति किं यत् प्रत्ययः भवितुम् अर्हति तस्मात् अत्र ण्यत् प्रत्ययः विधीयते सु इति अस्ति शून्य अभिषवे इति धातु पश्यतु एतद् भवन्तः जानन्ति यदा धात्वादेः शः सः भवति अर्थात् धातोः आदौ यः षकारः भवति प्रक्रियायां सः सकारः भवति अभिषवः इत्यर्थे सु इति धातु भवति तत्र सुनोति सुनुतः सुन्वन्ति इति तत्र रूपं भवति सुनोति सुनुतः सुन्वन्ति इति शून्याभिषवे इति धातु तस्मात् सु धातोः तत्र किं भवति ण्यत् प्रत्ययः भवति कः धातुः अस्ति सु इति अस्ति ततः ण्यत् प्रत्ययः तत्र आ इति उपसर्गः अपि अस्ति आ इति उपसर्गः आ सु य इति भवति एतस्य सूत्रार्थः तु विशेषतया तत्र आङ्पूर्वाद् सुनोतेः यु वपि रपि लपि त्रपि चम इत्येतेभ्यः ण्यत् प्रत्ययः भवति इति सूत्रार्थः यतः अपवादः
एवमस्ति। सिद्धान्तकौमुद्यां तु किमपि नास्ति। सिद्धान्तकौमुदी तत्र एवमेव अस्ति। मनोरमा नास्ति, तथा एवं नास्ति इति सूत्रार्थः स्पष्टः। आङ्गपूर्वात् सुनोते सुनोतेः यु वपि रपि लपि त्रपि चम इत्येतेभ्यश्च ण्यत् प्रत्ययः भवति। इदानीम् एकम् एकं रूपं पश्यामः वयम्। एकं रूपं दृष्ट्वा अद्यतनसंवादं समापयामः। तदनन्तरं किमस्ति, रूपं किं भवति, तत्र आसाव्यम् इति भवति, ण्यत् प्रत्ययः। तदनन्तरम् उकारस्य तत्र वृद्धिः भवति। उकारस्य वृद्धिः भवति चेत् किं भवति, अचोजनिति आ अनन्तरं किं भवति, सौ य इति भवति। रैट्। तदनन्तरं किं भवति, तत्र वान्तोयि प्रत्यये इति सूत्रेण तत्र आ साव इति भवति, आसाव य इति भवति, आसाव य। तदनन्तरं मिलित्वा आसाव्य इति भवति, आसाव्य आसाव्य इति रूपं भवति, आसाव्यम् इति आङ्गपूर्वक आसाव्यम् इति अवादेशे आसाव्यम् इति भवति। तत्र सुप्रत्यय अमादेशे पूर्वरूपे आसाव्यम् इति। आसाव्यम् इति भवति। एतावदेव। इदानीम् अग्रिमधातूनाम् अन्य इतरधातूनां परिचयः, अनन्तरं तेषां कथं रूपव्युत्पत्ति इति विषये वयम् इदानीम् अद्य अस्माकं वर्गः अत्र समाप्यते। सोमवासरे एतस्मिन् विषये सोमवासरे वयम् एतस्य सूत्रस्य अन्य उदाहरणैः सह वयं सोमवासरे अस्माकं वर्गस्य पुनः आरम्भं कुर्मः। इदानीं वयम् अत्र समापयामः। अनन्तरेण समाप्तिं कुर्मः वर्गस्य। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।